अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमापि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं तथा कुरु यथात्मवान् श्रेयो हि ज्ञानामभ्यासाच् ज्ञानाद्यानं विशिष्यते ध्यानात् कर्मफलान्त्यागास्त्यागाचान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रा करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकानो द्विजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यताः सर्वरारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न रुषति न द्वेष्टि न शोचति न काङ्क्षति शुभपरित्यागी भक्तिमान्यः स मे प्रियः समाशत्रौ च मित्रे च तथा मनापमानयोः शीतोष्णसुखदुःखेषु समासङ्गविवर्जिताः तुल्या निन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नराः ये तु धर्म्यमित्रमदं यतोक्तं परिपासते श्रद्धानामत्परमा भक्ततास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।